भर्तृहरिनीतिशतकं मङ्गलाचरणं दिक्कालाद्यनवच्छिन्नानन्तचिन्मात्रमूर्तये स्वानुभूत्येकमानाय नमः शान्ताय तेजसे मूर्खपद्धति बोद्धारो मत्सरग्रस्ताः प्रभवः स्मयदूषिताः अबोधोपहताश्चान्ये जीर्णमङ्गे सुभाषितम् अज्ञः सुखमाराध्यः सुखतरमाराध्यते विशेषज्ञः जानलवदुर्विदग्धं ब्रह्मापितं नरं न रञ्जयति प्रसह्यमणिमुद्धरेन्मकरवक्त्रदंष्ट्रान्तरात् समुद्रमपि सन्तरेत् प्रचलदूर्मिमालाकुलं भुजङ्गमपि कोपितं शिरसि पुष्पवद्धारयेत् न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् लभेत सिकतासु तैलतमपि यत्नतः पीडयन् पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दितः कदाचिदपि पर्यटन् शशविषाणमासादयेत् न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् व्यालं बालमृणालतन्तुभिरसौ रोद्धुं समुजृम्भते भेत्तुं वज्रमणिं शिरीषकुसुमप्रान्तेन सन्नह्यति माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेरीहते मूर्खान्य प्रतिनेतुमिच्छति बलासूक्तैः सुधास्यन्दिभिः स्वायत्तमेकान्तहितं विधात्रा विनिर्मितं छादनमज्जतायाः विशेषतः सर्वविदां समाजे विभूषणं मौनमपण्डितानां यदा किञ्चिज्जोऽहं द्विप इव मदान्धः समभवं तदा सर्वज्ञोऽस्मीत्यभवदवलिप्तं मम मनः यदा किञ्चित् उधजनसकाशादवगतं तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः कृमिकुलचितं लालाक्लिन्नं विगन्धिजुगुप्सितं निरुपमरसप्रीत्या खादन् खरास्थिनिरामिषं सुरपतिमपि श्वापार्श्वस्थं विलोक्य न शङ्कते न हि गणयति क्षुद्रो जन्तुः परिग्रहफल्गुतां शिरः शार्वं स्वर्गात् पशुपतिशिरस्तक्षितिधरं महीध्रादुत्तुङ्गादवनिमवनेश्चापि जलधिम् अधो गङ्गासेयं पदमुपगतास्तोकमधवा विवेकभ्रष्टानां भवति विनिपातः शतमुखः शक्यो वारयितुं जलेन हुतभुक्छत्रेण सूर्यातपो नागेन्द्रो निशिताङ्कुशेन समदो दण्डेन गौर्गर्दभः व्याधिर्भेषजसङ्ग्रहैश्च विविधैर्मन्त्रप्रयोगैर्विषं सर्वस्यौषधमस्ति शास्त्रविहितं मूर्खस्य नास्त्यौषधम्।